ओम श्री गुरुभ्यो नमः। हरि ओम। शुक्लांबरधरं विष्णुं सहिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजित शङ्खचक्रं कौमोदकी सरसिजं करुणासमुद्रं राधा सखायम् अतिसुन्दर मन्दहासं पातालयेश मनिषं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं भगवत् महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत् भाति साक्षात् पुरुभवनपुरे अन्धभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यतन्यत् तन्वा वाचादिया वा भजति बदचनः श्रुततेव स्फुटेयम्। एते तावत् वयं तो स्थिरतर मनसा विश्वपीडा बहत्यै निःशेषात्मानमेनं कुरु पवनपुराधीश मेवाश्रयामः। सत्यं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूते भूतेन्द्रियस्थे वपुरिति बहुशा श्रूयते व्यासवाक्यम्। तत् तत्त्वच्चत्वात्यदच्चादित परसुखचित् गर्भ निर्भास्य रूपं तस्मिन् धन्या रमन्ते श्रुतिमति मथुरे सुग्रहे विग्रहे ते निष्कम्भे नित्यपूर्णे निरवधि परमानन्द पीयूष रूपे निर्लेनानेक मुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धो कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा तन्कस्मान्नो निष्कलस्त्वं सकल इति वच त्वत्कला स्वेव भूमन् निर्व्यापारोऽपि निष्कारणमभजसे यत्क्रियामीक्षणाख्या तेनैवोतेदि लीना प्रकृति सति कल्पादिकाले तस्या संशुद्धमंशं कमपि तमविरोधायकं सत्वरूपं सत्वं हृत्वा ददासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधर ललितकला यावळी केलिकारं लावण्यस्यैकसारं सुकृति जनदृशां पूर्णपुण्यावतारं लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चिन् सञ्चिन्तकानां वपुरनुकलये मारुताघारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवके तावका जीवभाजा इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चेचीव कतौ वा
मधुरतरमिदं तत्त्वबुच्चित्रचाध्रं तेन नेत्रैः श्रोत्रैश्च पीत्वा परम परमरसुख परमरससुधां बोधिभूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तेन तेन बिस्तत्ति तानपि अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिञ्च इत्थं निःशेषलभ्यो निरवति निरवति फल पारिजातो हरे त्वं क्षुत्रं तं चक्रवाठी द्रुममभिलक्षति व्यर्थमर्था व्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मतत्त्वं निषेचात् ऐश्वर्याधीशते तेन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वयि उच्चैरारमन्दे प्रतिपदमधुरे चेतनास्फीतभाग्या त्वं चात्मा राम एव त्यतुल गुणगणा धारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर निलयं विश्वतेजो हराणां तेजस्संहारि वीर्यं विमलमभियशो निःस्पृहै सोपगीतम् अङ्गासङ्गा सदा श्री अखिल विदिशति न क्वापि न संगवार्ता तत्त्वाताकारघारवासिन् मुरहर भगव छन्द शब्द मुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवन् रूपवर्णनम् सूर्यस्पर्तिक्रीटमूर्त्वतिलक प्रोद्भासि भालान्तरम् कारुण्याकुलनेत्रमात्रहसितो लासं सुनासापुटं खण्डोत्यत्मकराभकुण्डलयुगं खण्डोज्ज्वलत्कौस्तुभं त्वत्रूपं वनमाल्यहार्यपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गनाथममः रत्नाङ्गुलीयाङ्गित श्रीमद्बाहु चतुष्कचङ्क अधगता शङ्कारि भङ्केरुहा काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरां लम्बिनी आलम्भे विमलाम्बुज प्रतिपतां मूर्तिं तवार्तिचितम् यत्रैलोक्यमखीयसोऽभिमखितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोद्भि मधुरं माधुर्यधुर्यातपि सौन्दर्योत्तरतोऽपि सुन्दरतरं कत्रोपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो मधुरात्मकं तव वपुस् प्राप्य सम्पत्मयी सा देवी परमोत्सुक चिरतरं नास्ते स्वभक्तेष्वपि नेतेनास्याभत कष्टमच्युत विभो त्वत्रोपमानोज्ञः प्रेम धैर्यमयाध चापलफलात् चापल्यवार्तोद्भूत् वार्तोत्तभूत्
लक्ष्मी तावकरामणीयक हृदवयम् हृद लक्ष्मी तावकरामणीयक हृदवेयम् पर परेष्वैस्त्रेपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एत्वद्ध्यानगुणान कीर्तनरस सक्त्या हि भक्त्या जनाः तेष्वेषा वसति स्थिरै वदयित प्रस्तावदत्तादरा एवं बोधमनोज्ञान वसुधा निष्यन्त संयोह्यहम् तत्रोपं परचिन्त सान्त्यनय नमयं चेतोहरं शृण्वताम् सत्यत् प्रेरयेमतीमदयते रोमाञ्जयन् यक्तहं व्यासिञ्चत्यपि शीतबाष्पवसरै आनन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगात्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरै गीयते सौन्दर्यैकरसात्मकोकत्वयि खलो प्रेमर्थकस्मात्मिका भक्तिर्निश्रममेव विश्वपुरुषै लभ्या रमावल्लभ निष्कामं नियतस्त्वधर्मचरणं यत्कर्म्य योगीविदं तद्धूरेत्यफलं पणिद ज्ञानोपनानोप्यलभ्यं पुनः तत्त्वं व्यक्ततया सुदीर्घमधुरं चिन्त्यस्य तस्यात् विभो तत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यात्यासकराणि कर्म पटलान् आचर्य निर्यन्मनाः बोधे भक्तिपदे तथा वयुप्युचितचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वभूत् ब्रह्माख्य मन्ये पुनः शिच्छातान्त्रपुरृते विचिन्त्य बहुभिः चिन्त्यन्ति जन्मान्तरैः तद्भक्तिस्तु कतारसामृतजरी निर्मञ्जनेन स्वयं चिन्त्यन्ति विपुलप्रबोध पदवीमक्लोशता सत्त्वनीवती सत्यसित्यकरी जयत्ययि विभो सैवास्तु मे त्वत्पथ प्रेम प्रौढिरसान्ध्र तातृतवतरम् पातालयातीश्वर इति श्रीमन्नारायणीये भगवन् रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते। अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च
पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणगताः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गतक्लिष्टं कष्टं तव चरणसेवारसभरेभ्यनासक्तं चित्तं भवति पदविष्णो कुरुदया भवत्पादाम्बोजस्मरणरसिको नामनिवहान् अहं गायं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लिभ्यन्तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन्न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु कूटात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति शस्वैरं सततपरिनिर्बाधपरचित् सदानन्दात्वैदप्रसर परिमग्ना किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमये अशेषक्लेशौखन् न खलु हृदि सन्देहकणिका न चेत् व्यासस्योक्तिस्तव च वचनन्नैकमवचः पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमतुरात् त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दात्वैदं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान्मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूदादिव्याधि प्रसभचलिते मामगहृति त्वदीयन्तरूपं परमसुखचिद्रूपमुदीयात् उदञ्जत्रोमाञ्चोकलितबहुहर्षाश्रुवनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहादीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहुपरितप्ये च किमितम् अकीर्तिस्ते मा भूत् वरद कदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावतुदीयातहं तावद्देव रहितविविधार्थप्रलपितः पुरक्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवतु वासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढधातिभिर्यमये अराप्लवादि नियमैश्च पाविताः कुर्महे दृढममि सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभ्युयम्य निर्मलाः इन्द्रियाणि विषया तथा प्रकृत्या स्मगे भवतु वासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारये मधुषणां मुहुर्मुहुः
तेन भक्तिरसमन्तराद्रताम् ऊत्वहेम भवदङ्घ्रिचिन्तका विस्फुटावपय पेतसुन्धरम् त्वत्वपुः सुचिरशीलनावशत् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रया ध्यायैतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरता कृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते तत्समात्स्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् इत्थमप्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवा मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम सुखनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मंशो मोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाशरैरुन्नयत्यज सुषुम्नया शनैः लिङ्गतेऽहमति सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमुत्ततः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षकैरुत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमः प्रालये यदा शेषवक्त्रदहनोष्मणार्त्यते ईयते भवतु पाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते सौविभित्य जगदण्डमेजसा तस्य च क्षितिभयो महो निलद् यो महत्प्रकृतिसप्तवावृत्तिः तत्तदात्मगतया विशन् स सुखी यादिते पदमनावृतौ विभो अर्चिरादिगतिविश्रुतौ व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पंचमं दशकं विराट पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च ददामृतं च समभून् नान्हो न रात्रे स्थितिः तत्रैकत्वमशिष्यतः किल परानन्दप्रकाशात्मन कालकर्मण गुणाश्च जीवनिवहः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवत्सम्भवः एवं षट्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चक्षुभे त्रिभुवनि भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावो बिच प्रातुर्भूया गुणान् विकास्य विदुदुस्तस्या सहाया क्रियाम्
माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताधपवता संज्योतिता च स्वयं माया सा खलु बुद्धि तत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोधि बहुलं विष्णो भवत्प्रेरणात् यो सोऽहं च त्रिगुणक्रमात् त्रिविधथा मासाद्य वैकारिकः भूयस्तैजसतामसा विधिभवम् नाद्येन सर्व सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यस्विनः वह्नीन्द्राच्युतमित्रगान् विधि श्रीरुद्र शारीरकान् भूमन्मानसभूत्यहङ्कृतिमिलच् चित्ताख्यवृद्ध्यन्वितं तस्यान्तःकरणौ विभो तव बलात् सद्वांश एवासृजत् जातस्तैजसतोतशेन्द्रियगणस्तत्तामसां सात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनि त्वद्बलात् शब्दाद्योम ततः ससर्जित विभो स्पर्शन्ततो मारुतं तस्मात् रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनात् धात्यान्तधर्मान्वितं भूदग्राममिव मिमन्थवमेव भगवन् प्रकाशयस्तामसात् एथे भूतगणास्ततेन्द्रियगणा देवाश्च जातः प्रकृत नो चेकुर्भुवनान्तर्निर्मितिविधौ देवैरमीभिस्तदा सूक्तिभिर्नुतगुणस्तद्वन्त्यमून्या विशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डव्यताः अण्डन्थत् पूर्वसृष्टसलिले तिष्ठत् सहस्रां समा निर्भिन्दन् कृताश्च चतुर्दश जगद्रूपं विराडाह्वयम् साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमं त्रायस्य सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगतात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानो किञ्चोरुभागयुगलौ वितलातलाते द्वे क्षोणीतलं जगन्नम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च धनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्
प्यन्ये निबद्धपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्धरोतरोष्टौ तारागणाश्च दशनाशमनश्च द्रंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलौन्वचनमीश सकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते अस्त्युष्टसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहौ चारूरुयुग्मचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यश्चरीत्समुदयस्तरवश्च रोम जीयादिदौ वपुरणिर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट् देहस्य जगतात्मत्ववर्णनं नाम चेति षष्ठमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं संशन्ति हिरण्यगर्भमखिलैत्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकार विकसन्ना नास्ति तृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः समपश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमवशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् तौ मामवदत् पुमानिति जलापूर्णजगन्मण्डले दिक्षुद्वीक्ष्य किमप्यमीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्रतपसा तेन त्वमाराधितः तस्मै दर्शितवामसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः
सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिष्यामावदात्ति तत्विषयः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्तताभितोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विधुल्लता तुल्यया विश्वोन्मादनहृदघात्रलतया विदोतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य भवन्तस्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदीप्राकृतिः श्रीवत्साङ्कितमार्तकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तवरूपमैक्षतभिदिस्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्द्रप्रसन्नाननम् राजत्कम्बुगारिदीपपङ्कजधर श्रीमद्भुजामण्डलम् षष्ठुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्भासयेत् दृष्ट्वा सम्भृदसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादयः द्वैताद्वैतभवत्स्वरूप परमित्याचष्टं तं त्वां भजे आताम्रे चरणे विनम्र ममथ तं हंस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयम् सृष्टौ तं समुदेरयत् स भगवन्नुल्लासयोल्लागताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनम् वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदात् सृष्टिं चक्रे पूर्वकल्पोपमाना सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनेर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्
प्राग्ब्राह्मकल्पजनुषाञ्च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चादशाब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्वशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिं व्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयस्वां किल विश्वनाथ विबुध्यच्च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु दधाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रात् उदन्ति तं किञ्चन दिव्यपद्मम् निलीननिःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुह कुड्मलन्ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामधिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरौ विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविगूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् स एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगत् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही
शतेन परिवत्सरैर्दृढसमाधिबन्धो लसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तदृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोलसत्कटकहारकेयूरयुङ्क युङ्मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभङ्गलसत्लोलसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो मुपदमुपैषि दिष्ट्यादृशो कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णित स्वगुणभं हि मा पाहि माम् लभस्व भुवनत्रयीरचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्व किल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमाददा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोत्थ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानोद्भूतः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवते कदेशः नामानि मे कुरु पदानि च हा विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्तय दत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाभिरचनाय च सादरन्तम् रुद्राभिसृष्टभयताकृतिरुद्रसङ्ग सम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजा सृजतपश्चरमङ्गलायेत्याचष्टतं कमलभोर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृञ्जन्नथ कर्तमञ्च वाणीं विधाय विधिरङ्गज सङ्कुलोऽभूत्
त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तपो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजानन गणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृत्तिम् आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्याम् च मानुषकुलानि विवर्ध्ययं त्वम् गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने गतापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतम् मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विभिक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवताश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भयस्त्रिभिर्मान् उपेतमित्यातकृपन्यकादीः त्वदीयभृत्यावत काश्च पातौ सुरारिवीरा उदितौ त्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाभिवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषाण्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गतावान् ततो जलेशात् सदृशं भवन्तं निशम्य भभ्राम गवेशयं स्वान् भक्तैकदृश्यः कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश। इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं न इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्याक्षोत्पत्तिः हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च
स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्त्ये हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्ब थास्त्वम् अभ्रे तथा विधमुदीक्ष भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितः घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुगुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधाः सलीलम् अभ्युत्तरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूत घोरसलिला जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति 12 दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ 13 दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावत् वरद भवदन्वेषणपरम् चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात्
अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्वन्तन् दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता वृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्यासञ्झातः प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिंस्तव खलु गदायान्दिति भुवः गदाघाताद् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन् दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहा जिह्वायान्ते परम परपुरुषकर्णेश चमसाः विभो सोमो वीर्यौ वरदगळदेशे प्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्थं दशकं कपिलो वाक्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुकन्निनाय समये खलु तत्र कर्दमाख्यः दृगिनच्चाय भवस्तदीयवाच धृतसर्गरसो निसर्गरम्यं भगवन् स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मं हसितोल्लसिताननविभो त्वं
वपुराविष्पुरुषे स्वकर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयिता नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वकदिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टग समगात् कर्दममागति प्रतीक्षम् मनुनोपहृदां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निवृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्त हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निज भर्तुर्गिरा भवन्निषेवा निरताया मथ देव देवहूत्यां कपिलस्तवजायथा जनानां प्रदयिष्यन् परमात्मतत्त्वविद्यां वनमेयुष कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितन् त्वं परिपाहि मां गतौ गात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसक्त बन्धकृत्तेष्वसक्त त्वमृतकृदपरुन्दे भक्तियोगस्तु शक्तिं महदनुकमलभ्या भक्तिरेवात्र साध्य कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृति महदहंकार च मात्रा च भूतान्यपि कृतपि दशाक्षी पुरुषः पञ्चविंशक इति विदित विभागो मुच्यते सौ प्रकृत्य कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाच्यते पुरुषोऽयं यदित् सजति तस्यां तद्गुणास्तं भजेत्रन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपातैरसनाद्यैर्मदङ्गं गरुडसमधिरूढन् दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघ प्रत्यचित्तानुवृत्तिः भवति परमभक्ति सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिनिधमनुपुष्णन् स्त्रीजितो बाललाली विशदिः गृहसक्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठर किन्नो जातबोधोऽभ्यकाण्डे प्रसवगलितबोधपीठयोल्लङ्घ्य बाल्यं पुनरपि पदमुख्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थ
समस्तः स च निपतति काले दक्षिणात्वोपगामि मयि निहितमकामं कर्मदूतपथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनदिदार्थौ वर्तसे प्रागुदीक्ष्यां परम किमु बहुक्त्या तत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वयि पादस्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्च तनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रवौषुर्नुनुः सुरौघाः दैत्यां सहस्रकवचं कवचैः परीतं सहस्रवत्सरतपः समराभिलव्यैः पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वां भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोऽथ ते शतमपोबलनिस्सहात्मा दिव्यङ्गना परिवृतं प्रजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसन्त्विहजुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामधैषां प्रादर्शयस्व परिचाकरकातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीन्ताम् दृष्टोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवद्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात्
भक्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलानलया रजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वम् यज्ञे च वैरपि शुने स्वसुतां व्यमानीत् क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षः देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तदशं दशकम् ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्षन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंसाम् आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः तामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसात्वितचित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितत्स्वमुदयत् करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतिः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तम् दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथा स्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ
आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमातृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुज्ञा शान्त्या प्रसन्नहृदयाद्दनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन् ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वम् वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम् नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते अथ अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनः वनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराधैरुपरि निहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौख्ये मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिनेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनात्या कबलितसम्पदं धरित्रीम् आक्रान्तान् निजधनुषा समामकाशीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुजितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानै यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुः शतमखविएत्य नीचवेषः कृत्वाश्वन् तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनीं हरन्तम् वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतुः समाप्तौ साक्षात् त्वं मधुरिपिमैक्षथात् स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठाः सनकमुखान्नीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः
स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्कटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममीजलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवतात्मताययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्तावदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदाम् अवाप्य कान्तान्तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तक्ष्णनाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षञ्च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।